हरिर्हरति पापानि दुष्टचित्तैरपि स्मृतः अनिच्छयापि संस्पृष्टो दहत्येव हि पावकः स गङ्गा स गया सेतुः स काशी स च पुष्करम् जिह्वाग्रे वर्तते यस्य हरिरित्यक्षरद्वयम् वाराणस्याङ्कुरुक्षेत्रे नैमिषारण्य एव च यत्कृतम् तेन येनोक्तम् हरिरित्यक्षरद्वयम् पृथिव्याम् यानि तीर्थानि पुण्यान्यायतनानि च तानि सर्वाण्यशेषाणि हरिरित्यक्षरद्वयम् गवाङ्कोटिसहस्राणि हेमकन्यासहस्रकम् दत्तम् स्यात्तेन येनोक्तम् हरिरित्यक्षरद्वयम् ऋग्वेदोऽधयजुर्वेदः सामवेदोऽप्यथर्वणः अधीतस्तेन येनोक्तम् हरिरित्यक्षरद्वयम् अश्वमेधैर्महायज्ञैः नरमेधैस्तथैव च इष्टम् स्यात्तेन येनोक्तम् हरिरित्यक्षरद्वयम् प्राणप्रयाणपाथेयम् संसारव्याधिनाशनम् दुःखात्यन्तपरित्राणम् हरिरित्यक्षरद्वयम् बद्धः परिकरस्तेन मोक्षाय गमनम् प्रति सकृदुच्चारितम् येन हरिरित्यक्षरद्वयम् हर्यष्टकमिदम् पुण्यम् प्रातरुत्थाय यः पठेत् आयुष्यम् बलमारोग्यम् यशो वृद्धिः श्रियावहम् प्रह्लादेन कृतम् स्तोत्रम् दुःखसागरशोषणम् यः पठेत् स नरो याति तद्विष्णोः परमम् पदम्।